शब्द के अंत में याह जोड़ने पर इनका सही रूप बन सकता है। सा देवी देवी, देव्याः नाम सरस्वती, देव्याः नाम किम्? देव्याः नाम सरस्वती। एषा नर्तकी। आभूषणम् आभूषणम्, कस्याः आभूषणम्? नर्तक्याः आभूषणम्। कस्याः आभूषणम्? नर्तक्याः आभूषणम्। गृहिणी, सा गृहिणी। कण्ठहारः, कस्याः कण्ठहारः? गृहिण्याः कण्ठहारः। कस्याः कण्ठहारः? गृहिण्याः कण्ठहारः। उत्तमम्। इसी प्रकार पार्वती, नलिनी, नदी इत्यादि ईकारांत स्त्रीलिंग शब्द हैं। इनका रूप पार्वत्याः, नलिन्याः इत्यादि में बन सकता है। पुस्तकम्, पुस्तकस्य नाम श्रीमद्भगवद्गीता। पुस्तकस्य नाम किम्? पुस्तकस्य नाम श्रीमद्भगवद्गीता। काव्यम्, काव्यस्य नाम श्रीभार्गवराघवीयम्। काव्यस्य नाम किम्? काव्यस्य नाम श्रीभार्गवराघवीयम्। अस्माकं देशस्य नाम किम्? अस्माकं देशस्य नाम भारतम्। देशस्य नाम किम्? देशस्य नाम भारतम्। शिक्षकस्य नाम किम्? शिक्षकस्य नाम विश्वासः। साधु साधु। उदयनः, उदयनस्य। सुधीरः, सुधीरस्य। गीता, गीतायाः। प्रिया, प्रियायाः। राजेश्वरी, राजेश्वर्याः। श्रीलक्ष्मी, श्रीलक्ष्म्याः। एवं रूपाणि भवन्ति। वयम् इदानीम् एकम् अभ्यासं कुर्मः। रामः अस्ति, सर्वे रामस्य वदन्ति। रामः, रामस्य। कृष्णः, कृष्णस्य। प्रमोदस्य। बाहुलालस्य। रामानन्दस्य। रामचरणस्य। राधेश्यामस्य। शिक्षकस्य। लेखकस्य। छात्रस्य। पुस्तकस्य। फलस्य। पुष्पस्य। मन्दिरस्य। नगरस्य। सीतायाः। सीतायाः वदन्तु। सीतायाः। राधायाः। अनितायाः। मालविकायाः। कवितायाः। सुशीलायाः। शबानायाः। पत्रिकायाः। गंगायाः। शारदायाः। भारत्याः। भारत्याः वदन्तु। भारत्याः। नद्याः। लेखन्याः। राख्याः। राखी, राख्याः। अङ्कन्याः। रामस्य। रामस्य। बहु समीचीनम्। रामः दशरथस्य पुत्रः। रामः कस्य पुत्रः? रामः दशरथस्य पुत्रः। कृष्णः वसुदेवस्य पुत्रः। कृष्णः कस्य पुत्रः?
कृष्णः वसुदेवस्य पुत्रः रामः सीतायाः पतिः रामः कस्याः पतिः रामः सीतायाः पतिः लक्ष्मणः ऊर्मिलायाः पतिः लक्ष्मणः कस्याः पतिः लक्ष्मणः ऊर्मिलायाः पतिः कृष्णः रुक्मिण्याः पतिः कृष्णः कस्याः पतिः कृष्णः रुक्मिण्याः पतिः वसुदेवः देवकी वसुदेवः कस्याः पतिः वसुदेवः देवक्याः पतिः उत्तमम् दिल्ली भारतस्य राजधानी दिल्ली कस्य राजधानी दिल्ली भारतस्य राजधानी लखनऊ कस्य राजधानी लखनऊ उत्तरप्रदेशस्य राजधानी बेंगळूरु कस्य राजधानी बेंगळूरु कर्नाटकस्य राजधानी बहु समीचीनम् वाल्मीकिः रामायणस्य लेखकः वाल्मीकिः कस्य लेखकः वाल्मीकिः रामायणस्य लेखकः व्यासः महाभारतस्य लेखकः व्यासः कस्य लेखकः व्यासः महाभारतस्य लेखकः उत्तमम् वयम् इदानीम् एकम् अभ्यासं कुर्मः अहम् एकं कोष्टकं दर्शयामि सर्वे अभ्यासं कुर्मः दशरथः पुत्रः रामः दशरथस्य पुत्रः रामः वदन्तु दशरथस्य पुत्रः रामः उत्तमम् शिवस्य पुत्रः गणेशः वसुदेवस्य पुत्रः कृष्णः रावणस्य पुत्रः मेघनादः रामस्य पुत्रः यवः धृतराष्ट्रस्य पुत्रः दुर्योधनः अर्जुनस्य पुत्रः अभिमन्युः रघुवंशस्य लेखकः कालिदासः रघुवंशस्य लेखकः कालिदासः रामायणस्य लेखकः वाल्मीकिः महाभारतस्य लेखकः व्यासः हर्षचरितस्य लेखकः बाणः कर्णभारस्य लेखकः भासः उत्तमम् उत्तमम् सीतायाः पतिः रामः वदन्तु सीतायाः पतिः रामः ऊर्मिलायाः पतिः लक्ष्मणः सत्यभामायाः पतिः कृष्णः पार्वत्याः पतिः शिवः देवक्याः पतिः वसुदेवः मण्डोदर्याः पतिः रावणः दमयन्त्याः पतिः नलः यदि कोई शब्द अकारांत नहीं है तो हम उस शब्द के अंत में महोदय शब्द का प्रयोग कर सकते हैं। जैसे गांधी गांधी महोदयस्य हिलरी हिलरी महोदयस्य अब्दुल्ला अब्दुल्ला महोदयस्य। इसी प्रकार महिला के लिए महोदया शब्द जोड़ेंगे। जैसे रेणु रेणु महोदयायाः अमीनबी अमीनबी महोदयायाः मेरी मेरी महोदयायाः। महोदय के स्थान पर महाभाग महाशय इत्यादि शब्दों का भी प्रयोग किया जा सकता है। जैसे गांधी गांधी महाभागस्य हिलरी हिलरी महाभागस्य। रेणु रेणु महाभागायाः अमीनबी अमीनबी महाभागायाः। वयम्
अद्यापि एकस्य सुभाषितस्य अभ्यासं कुर्मः। भवन्तः इदानीं सुभाषितं शृण्वन्तु। अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् वसुधैव कुटुम्बकम् वसुधैव कुटुम्बकम्। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। लोके द्विविधाः जनाः भवन्ति। केचन लघुमनस्काः, ते चिन्तयन्ति एषः मम जनः, एषः मम जनः न इति चिन्तयन्ति। अन्ये केचन सन्ति महात्मानः, उदारचरिताः, ते चिन्तयन्ति जगत् एव मम कुटुम्बः, लघुकुटुम्बः। तेषां दृष्ट्या समग्रः प्रपञ्चः एव मम कुटुम्बः। सज्जनाः एवं चिन्तनं कुर्वन्ति। यह अपना है, यह पराया है, ऐसा भेदभाव तो छोटे हृदय वाले लोग ही कर सकते हैं। उदार हृदय वाले लोग पूरे विश्व को एक छोटा परिवार समान ही मानते हैं। धन्यवादः।